ॐ अथ कीलकम् ॐ अस्य श्री कीलकमन्त्रस्य शिवऋषि अनुष्टुप् छन्दः श्रीमहासरस्वती देवता श्रीजगदम्बा प्रीत्यर्थम् सप्तसती पाठाङ्गत्वेन विनियोगः ॐ नमः शण्डिकायै मार्कण्डे उवाच ॐ विशुद्धज्ञानदेहाय त्रिवेदी दिव्यचक्षुषे श्रेयः प्राप्तिनिमित्ताय नमः सोमादधारिणे सर्वमेतद्विजानीयान् मन्त्राणामभिकीलकम् सोऽप्यक्षेममवाप्नोति सततम् जाप्य तत्परः सिद्ध्यन्त्युचारणादीनि वस्तूनि सकलान्यपि एतेन स्वताम् देवी स्तोत्रमात्रेण सिद्ध्यति न मन्त्रो नौषधम् तत्र न किञ्चिदपि विद्यते विना जाप्येन सिद्ध्येत सर्वमुच्चाटनादिकम् समग्राण्यापि सिद्ध्यन्ति लोकशङ्कामिमाम् हरः कृत्वा निमन्त्रयामाश सर्वमेवमिदम् शुभम् स्तोत्रम् वै चण्डिकायास्तु तच्च गुप्तम् चकारसः समातिर्न च पुण्यस्य ताम् यथा वन्यन्त्रणाम् सोऽप्यक्षेममवाप्नोति सर्वमेव न संशयः कृष्णायाम् वा चतुर्दश्याम् अष्टम्याम् वा समाहितः ददाति प्रतिगृह्णाति नान्यथैषाम् प्रसीदति इत्थम् रूपेण कीलेन महादेवेन कीलकम् यो निष्कीलाम् विधायैनाम् नित्यम् जपति सङ्कुटम् स सिद्धः सह गणः सोऽपि गन्धर्वो जायते नरः न चैवाप्यगतस्तस्य भयम् क्वापीह जायते नापमृत्युवसंयाति मृतो मोक्षमवाप्नुयात् ज्ञात्वा प्रारभ्य कुर्वीत न कुर्वाणो विनश्यति ततो ज्ञात्यैव सम्पन्न मिदम् प्रारभ्यते बुधे सौभाग्यादिच यत्किञ्चित् दृश्यते ललनाजले तत्सर्वम् तत्प्रसादेन तेन जाप्यमिदम् शुभम् शनैस्तु जप्यमानेऽस्मिन् स्तोत्रे सम्प्रतिरुच्चकै भवत्येव समग्रापि ततः प्रारभ्यमेव तत् ऐश्वर्यम् यत्प्रसादेन सौभाग्यारोग्यसम्पदः सद्गृहानिपरो मोक्षः स्तूयते सालकिञ्जनै ॐ महाकाली महालक्ष्मी महासरस्वती दुर्गादेव्यै नमः।